ओम श्रीगुरुभ्यो नमः। हरि ओम। यज्ञस्य घोषत् घोषत् यज्ञस्य यज्ञस्य घोषदस्य घोषत् यज्ञस्य यज्ञस्य घोषदसि घोषदस्य घोषत् घोषदसि प्रत्युष्टं प्रत्युष्टमसि घोषत् घोषदसि प्रत्युष्टम् असि प्रत्युष्टं प्रत्युष्टमस्य प्रत्युष्टकं रक्षो रक्षः प्रत्युष्टमस्य प्रत्युष्टकं रक्षः प्रत्युष्टकं रक्षो रक्षः प्रत्युष्टं प्रत्युष्टकं रक्षः प्रत्युष्टा प्रत्युष्टा रक्षः प्रत्युष्टं प्रत्युष्टकं रक्षः प्रत्युष्टाः प्रत्युष्टमिति प्रदेष्टं रक्षः प्रत्युष्टा प्रत्युष्टा रक्षो रक्षः प्रत्युष्टा अरातयो रातयः प्रत्युष्टा रक्षो रक्षः प्रत्युष्टा अरातयः प्रत्युष्टा अरातयो रातयः प्रत्युष्टा प्रत्युष्टा अरातयः प्रप्रारातयः प्रत्युष्टा प्रत्युष्टा अरातयः प्रत्युष्टा इति प्रदेष्टाः रातयः प्रप्रारातयो रातयः प्रेयमियं प्रारातयो रातयः प्रेयं प्रेयमियं प्रप्रेयमगादगादियं प्रप्रेयमगात् यमगादिशनादिशनागादियमगादिशना अगादिशनादिशनागादगादिशना बर्हित् बर्हित् दिशनागादगादिशना बर्हिः दिशना बर्हित् बर्हित् दिशनादिशना बर्हिरच्छाच्च बर्हित् दिशनादिशना बर्हिरच्छा बर्हिरच्छाच्च बर्हित् बर्हिरच्छ मनुना मनुनाच्च बर्हित् बर्हिरच्छ मनुना अच्छ मनुना मनुनाच्छाच्च मनुना कृता कृता मनुनाच्छाच्च मनुना कृता मनुना कृता कृता मनुना मनुना कृता स्वधया स्वधया कृता मनुना मनुना कृता स्वधया कृता स्वधया स्वधया कृता कृता स्वधया वितष्टा वितष्टा स्वधया कृता कृता स्वधया वितष्टा स्वधया वितष्टा वितष्टा स्वधया स्वधया वितष्टा ते ते वितष्टा स्वधया स्वधया वितष्टा ते स्वधयेति स्वधया वितष्टा ते ते वितष्टा वितष्टा त आ ते वितष्टा वितष्टा त आ वितष्टेति वितष्टा त आते त आवहन्ति वहन्त्या ते त आवहन्ति आवहन्ति वहन्त्या वहन्ति कवयः कवयो वहन्त्या वहन्ति कवयः वहन्ति कवयः कवयो वहन्ति वहन्ति कवयः पुरस्तात् पुरस्तात् कवयो वहन्ति वहन्ति कवयः पुरस्तात् कवयः पुरस्तात् पुरस्तात् कवयः कवयः पुरस्तात् देवेभ्यो देवेभ्यः पुरस्तात् कवयः कवयः पुरस्तात् देवेभ्यः पुरस्तात् देवेभ्यो देवेभ्यः पुरस्तात् पुरस्तात् देवेभ्यो जुष्टं जुष्टं देवेभ्यः पुरस्तात् पुरस्तात् देवेभ्यो जुष्टं देवेभ्यो जुष्टं जुष्टं देवेभ्यो देवेभ्यो जुष्टमिहेह जुष्टं देवेभ्यो देवेभ्यो जुष्टमिह जुष्टमिहेह जुष्टं जुष्टमिह बर्हिर् बर्हिरिह जुष्टं जुष्टमिह बर्हिः इह बर्हिर् बर्हिरिहेह बर्हिरासद आसदे बर्हिरिहेह बर्हिरासदे बर्हिरासद आसदे बर्हित् बर्हिरासदे देवानां देवानाम् आसदे बर्हित् बर्हिरासदे देवानाम् आसदे देवानां देवानाम् आसद आसदे देवानां परिषूतं परिषूतं देवानाम् आसद आसदे देवानां परिषूतम् आसद इत्या आसदे देवानां परिषूतं परिषूतं देवानां देवानां परिषूतमस्यसि परिषूतं देवानां देवानां परिषूतमसि परिषूतमस्यसि परिषूतं परिषूतमसि वर्षवृद्धं वर्षवृद्धमसि परिषूतं परिषूतमसि वर्षवृद्धं परिषूतमिति परिसूतम् असि वर्षवृद्धं वर्षवृद्धमस्यसि वर्षवर्धमस्यसि वर्षवर्धमस्यसि वर्षवर्धमसि वर्षवर्धमस्यसि वर्षवृद्धं वर्षवर्धमसि देवबर्हिरसि वर्षवृद्धं वर्षवर्धमसि देवबर्हिः वर्षवर्धमिति वर्षवृद्धम् असि देवबर्हिर्देवबर्हिरस्यसि देवबर्हिर्मा मा देवबर्हिरस्यसि देवबर्हिर्मा देवबर्हिर्मा मा देवबर्हिर्देवबर्हिर्मा त्वा त्वा मा देवबर्हिर्देवबर्हिर्मा त्वा देवबर्हिरिति देवबर्हिः मा त्वा त्वा मा त्वान्वगन्वक् त्वा मा त्वान्वक त्वान्वगन्वक् त्वा त्वान्वङ् मा त्वान्वगन्वक् त्वा त्वान्वङ् मान्वक् त्वा त्वान्वङ् मा अन्वङ् मान्वगन्वङ् मा तिर्यक् तिर्यङ् मान्वगन्वङ् मा तिर्यक् मा तिर्यक् तिर्यङ् मा तिर्यक् पर्व पर्व तिर्यङ् मा तिर्यक् पर्व तिर्यक् पर्व पर्व तिर्यक् तिर्यक् पर्वते ते पर्व तिर्यक् तिर्यक् पर्वते पर्वते ते पर्व पर्वते राध्यासकुं राध्यासं ते पर्व पर्वते राध्यासं ते राध्यासकुं राध्यासं ते राध्यासमाच्छेत्त चेत्त राध्यासं ते राध्यासमाच्छेत्त राध्यासमाच्छेत्त चेत्त राध्यासकुं राध्यासमाच्छेत्त ते आच्छेत्त राध्यासकुं राध्यासमाच्छेत्त ते आच्छेत्त ते आच्छेत्त चेत्त ते मामाद आच्छेत्त चेत्त ते माम् आच्छेत्तेत्याह चेत्त ते माते ते मारिषकुं मृषं माते ते मारिषं
मारिषगं ऋषं मा मारिषं देवबर्हिर्देव बर्हि ऋषं मा मारिषं देवबर्हिः ऋषं देवबर्हिः देवबर्हि ऋषगं ऋषं देवबर्हिः शतवलिषगं शतवलिषं देवबर्हि ऋषगं ऋषं देवबर्हिः शतवलिषं देवबर्हिः शतवलिषगं शतवलिषं देवबर्हिः देवबर्हिः शतवलिषं विवि शतवलिषं देवबर्हिः देवबर्हिः शतवलिषं वि देवबर्हिरिति देवबर्हिः शतवलिषं विवि शतवलिषगं शतवलिषं विरोहरोह विशतवलिषगं शतवलिषं विरोह शतवलिषमिति शतवलिषं विरोहरोह विविरोह सहस्रवलिषाः सहस्रवलिषारोह विविरोह सहस्रवलिषाः रोह सहस्रवलिषाः सहस्रवलिषा रोहरोह सहस्रवलिषा विवि सहस्रवलिषा रोहरोह सहस्रवलिषा वि सहस्रवलिषा विवि सहस्रवलिषा सहस्रवलिषा वि वयं वयं वि सहस्रवलिषा सहस्रवलिषा वि वयं सहस्रवलिषा इति सहस्रवलिषाः हरिः ॐ हर नमः पार्वतीपतये हर हर महा